शृणु नामानि राहोश्च सैंहिकेयो विधुन्तुदः सुरशत्रुस्तमश्चैव फणिगार्ग्यायणस्तथा सुरागुर्नीलजीमूतसङ्काशश्च चतुर्भुजः खड्गखेटकधारी च वरदायकहस्तकः शूलायुधो मेघवर्णः कृष्णध्वजपताकवान् दक्षिणाशामुखरतः तीक्ष्णदंष्ट्रधराय च शूर्पाकारासनस्थश्च गोमेदाभरणप्रियः माशप्रियः कश्यपर्षिनन्दनो भुजगेश्वरः उल्कापातजनिशूलीनिधिपः कृष्णसर्परात् विषज्ज्वलावृतास्योरर्धशरीरो जाज्यसम्प्रदः रवीन्दुभीकरश्छायास्वरूपी कठिनाङ्गकः विषच्चक्रच्छेदकोत्कराळाशो भयङ्करः क्रूरकर्मातमो रूपः श्यामात्मा नीललोहितः किरीटी नीलवसनः शनिसामन्तवर्त्मगः चाण्डालवर्णोऽथास्व्यर्क्षर्भवो मेषभवस्तथा शनिवत् फलदः शूरोपसव्यगतिरेव च उपरागकरः सूर्यहिमांशुच्छविहारकः नीलपुष्पविहारश्च ग्रहः श्रेष्ठोऽष्टमग्रहः कबन्धमात्रदेहश्च यातु धानकुलोद्भवः गोविन्दवरपात्रं च देवजातिप्रविष्टकः क्रूरो घोरशनेर्मित्रं शुक्रमित्रमगोचरः माने गङ्गास्नानदाता स्वगृहे प्रबलादुःख्यः जन्मसिंहे राज्यदाता महाकायस्तथैव च जन्मकर्ता विधुरिपुमत्तको ज्ञानदश्च सः जन्मकन्या राज्यदाता